ओम नमो भगवते वासुदेवाय। अथ पंचदशो अध्याय। श्री भगवानुवाच। ऊर्ध्वमूलं अधःशाखं अश्वत्थं प्राहुरयम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवी। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवाला। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धे निमनोऽस्य लोके। न रूपमस्य तथोपलभ्यते नान्तो न चादि न च सम्प्रतिष्ठा। अस्मत्तिमेनं सुविरूढमूलं असङ्गशस्त्रेण दृढेन चित्त्वा। ततपदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूया। तमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ते प्रसृता पुराणि। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्ति मूढा पदमव्ययन्त। न तद्भासयते सूर्या न शशाङ्कनपावक यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांश जीवलोके जीवभूतसनातना। मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामति स्वरा। गृहीत्वेतानि संयाति वायुर्गन्धानि वासया। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवति। उत्क्रामन्तं स्थितं वापि भुञ्जानं वगुणान्वितं विमूढानानुपश्यन्ति। पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चेनं पश्यन्त्यात्मन्यवस्थितं। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसा। यदादित्यगतं तेज जगत् भासयतेऽखिलं। यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धिमामकम्।
गामा विश्व च भूतानि धारयाम्यमोजसा पुष्णामि चौषधि सर्वा सोमो भूत्वा रसात्मका अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्तं पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्ता स्मृतिर्ज्ञानमपोहनं च वेदेश्च सर्वे अहमेव वेद्या वेदान्तकृत् वेदविदेव चाहम् द्वाविमो पुरुषो लोके क्षर चाक्षर एव च क्षर सर्वाणि भूतानि कुटस्थाक्षर उच्यते उत्तमा पुरुषस्त्वन्या परमात्मेत्युदारिता यो लोकत्रयमाविश्य निवर्त्यव्यय ईश्वरा यस्मात् क्षरम् अतीतोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदे च प्रथिता पुरुषोत्तमा यो मामेव सम्मूढो जानाति पुरुषोत्तमा सा सर्वविद् भजति मां सर्वभावेन भारता इति गुह्यतमं शास्त्रम् इदमुक्तं मया नगा एतद्बुद्ध्वा बुद्धिमान् च कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।